ध्यानम् षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेद्दीप्सित सिद्धितं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयस्कन्द एव च अग्निगर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयपञ्चमप्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखप्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानि गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दश क्रौञ्चधारी पञ्चदश षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पति समो बुद्ध्या तेजसा ब्रह्मणत्समा कन्यार्धि लभते कन्यां ज्ञानार्धि ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्धि धनमश्नुते यद्यत् प्रार्थयते मर्त्य तत् सर्वं लभते ध्रुवम् ध्यानम् षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेद्दीप्सित सिद्धितं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयस्कन्द एव च अग्निगर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयपञ्चमप्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखप्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानि गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दश क्रौञ्चधारी पञ्चदश षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पति समो बुद्ध्या तेजसा ब्रह्मणत्समा कन्यार्धि लभते कन्यां ज्ञानार्धि ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्धि धनमश्नुते यद्यत् प्रार्थयते मर्त्य तत् सर्वं लभते ध्रुवम् ध्यानम्
षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेद्दीप्सित सिद्धितं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयस्कन्द एव च अग्निगर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयपञ्चमप्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखप्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानि गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दश क्रौञ्चधारी पञ्चदश षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पति समो बुद्ध्या तेजसा ब्रह्मणत्समा कन्यार्धि लभते कन्यां ज्ञानार्धि ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्धि धनमश्नुते यद्यत् प्रार्थयते मर्त्य तत् सर्वं लभते ध्रुवम् ध्यानम् षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेद्दीप्सित सिद्धितं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयस्कन्द एव च अग्निगर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयपञ्चमप्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखप्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानि गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दश क्रौञ्चधारी पञ्चदश षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पति समो बुद्ध्या तेजसा ब्रह्मणत्समा कन्यार्धि लभते कन्यां ज्ञानार्धि ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्धि धनमश्नुते यद्यत् प्रार्थयते मर्त्य तत् सर्वं लभते ध्रुवम् ध्यानम् षड्वक्त्रं शिखिवाहनं त्रिनयनं
चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेद्दीप्सित सिद्धितं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयस्कन्द एव च अग्निगर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयपञ्चमप्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखप्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानि गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दश क्रौञ्चधारी पञ्चदश षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पति समो बुद्ध्या तेजसा ब्रह्मणत्समा कन्यार्धि लभते कन्यां ज्ञानार्धि ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्धि धनमश्नुते यद्यत् प्रार्थयते मर्त्य तत् सर्वं लभते ध्रुवम् ध्यानम् षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेद्दीप्सित सिद्धितं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयस्कन्द एव च अग्निगर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयपञ्चमप्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखप्रोक्त तारकारी स्मृतो दश एकादशश्च सेनानि गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दश क्रौञ्चधारी पञ्चदश षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पति समो बुद्ध्या तेजसा ब्रह्मणत्समा कन्यार्धि लभते कन्यां ज्ञानार्धि ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्धि धनमश्नुते यद्यत् प्रार्थयते मर्त्य तत् सर्वं लभते ध्रुवम् ध्यानम् षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं
शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकम् पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्यायेद्दीप्सित सिद्धितं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयस्कन्द एव च अग्निगर्भस्तृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयपञ्चमप्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखप्रोक्त तारकारि स्मृतो दश एकादशश्च सेनानि गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दश क्रौञ्चधारी पञ्चदश षोडश शिखिवाहनः षोडशैतानि नामानि यो जपेत् भक्तिसंयुतः बृहस्पति समो बुद्ध्या तेजसा ब्रह्मणत्समा कन्यार्धि लभते कन्यां ज्ञानार्धि ज्ञानमाप्नुयात् विद्यार्थी लभते विद्यां धनार्धि धनमश्नुते यद्यत् प्रार्थयते मर्त्य तत् सर्वं लभते ध्रुवम्।